श्री हयग्रीव सम्पदास्तोत्रम्। हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते च वैकुण्ठ कवाटोद्घाटनक्षमः। श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम्।